अथ त्रयोदशोऽध्यायः। वृषराशेः कृत्तिकानक्षत्रस्य द्वितीयचरणम्। शिव उवाच नराणां पुण्यशीलानाम् इह जन्मसमुद्भवम् सुखं वक्ष्याम्यहं देवी पूर्वकर्मफलं यतः येन दत्तं पुरा दानं गोसुवर्णं गजादिकं तत्फलेन महादेव इह तस्मात् सुखं भवेत्। शरीरे जन्मतः कान्तिर्लक्ष्मीवान् गुणवानपि सौख्यं प्रभुज्यते नित्यम् पुत्रतो धनदस्तथा न रोगो जायते देवी दुःखं नैव कदाचन इह लोके सुखं भुक्त्वा कीर्तिमान् सुखमेधते। अथ वक्ष्याम्यहं देवी नक्षत्रे कृत्तिकाह्वये द्वितीयचरणे देवी पूर्वं यत्फलमुच्यते कान्यकुब्जो द्विजः कश्चित् इन्द्रशर्मेति नामतः पत्नी रुद्रमती देवी कुशीला कलहप्रिया वेदपाठरतो नित्यं षडङ्गस्य च पाठकः एकदा तत्र वै देशे कश्चित् क्षत्रिनराधिपः मरणे तस्य वै याते तद्विप्रस्य निमन्त्रणम् भुङ्क्ते तेन तदा देवी क्षत्रियस्य क्रियासु च गृहीतं तस्य वै दानं शय्यां चैव गजादिकम् सर्वं गृह्य गृहं गत्वा भुक्तं बहुदिनं प्रिये ततो बहुगते काले तस्य विप्रस्य पञ्चता संयातो यमलोके वै नरके च सुदारुणे भुक्तं स्वकर्मजं दुःखं युगमेकं वरानने गजव्याघ्रकृमेर्योनि ततो भुङ्क्ते पृथक् पृथक् मनुष्यत्वं ततः प्राप्य पूर्वकर्म विपाकतः पुत्रो न जायते देवी कन्यका विविधास्तदा मृतवत्सा भवेन्नारी रोगाश्च विविधाः प्रिये शान्तिं तस्य प्रवक्ष्यामि यतः पुत्रमवाप्स्यते गायत्री लक्षजाप्येन त्रयम्बकेन तथा प्रिये होमं चकारयामास षडंशं दानमेव च दशवर्णाश्च गां दद्यात् विधिवद् ब्राह्मणाय वै भोजयेच्छतसङ्ख्यं च ब्राह्मणं वेदपारगम् एवं कृतेन भो देवी पुत्रश्चैव प्रजायते रोगाणां च निवृत्तिः स्यात् पूर्वपापक्षयो भवेत् इति त्रयोदशोऽध्यायः।